आदिदेवो महादेवो देवेशो देवपुत्रो उत्तरो ब्रह्मो ज्ञानकं पुरातनः शरीरभूतपुष्पो दास्येन्द्रो गोविदक्षिणः सोमपावकपद्ममङ्कुरदिक्पुरसप्तमः विगतयोगे सप्तशस्तो राजावस्वासुदामरिः देवोनिवासः श्रीमुकुन्दोनिपरिक्रमः अम्बोनिधनगङ्गात्मानमोदयगिरियोतकः अधोमहारस्वादः वज्रोन्नतप्रमोदनः आनन्दोनन्दनौनन्दशक्तिधर्माद्विक्रमः मनःशिक्षकवाचा यत्नज्ञो मेधिनीपतिः प्रबलस्तुवाचक्षो महाशृङ्गदेवाचक्षते महागणाहो घोरिः उभ्यो कवीरो गहनो विश्वचक्रनिवासनः देवात्मागोद्रकृष्णोदिवसंवर्षणोदिवः वरुणो वारुणोदक्षपुष्टः सोमहात्मनाः भगवान्वः आनन्दीवनमाली हरायुधः आदित्यो ज्योतिरादित्यसहिष्णुतमः सुदन्वाखण्डभरसोद्धारणो द्रविणक्षुरः युगप्रच्छन्दकृत्या भगवानस्पतियोनितः त्रिसामस्थानवस्थामानिर्माणं देशिकं निकट अन्याहवृक्षमस्थान् गौर्मित्ताशान्तिपरायणं सुमागच्छान्ति दत्तकात्मककोलेयः कोलिलोगोपदग्भोक्ताक्षवाक्षवंशप्रियः अनिवर्तीय वृत्तात्मासंक्षेप्तात् क्षेमदुक्षिवः श्रीमत्समक्ता श्रीवास श्रीमतिश्रीमदाम्बरः